देवताभिवंदनम देवाभिवंदनम आटके बड़ी फूल उतारिए ना आपने कथू देवना देवताभिवंदनम देव तो चढ़ा जमना बस शांति आराम बोलो श्री भद्रेश्वर महादेव की जय। आटली बड़ी संख्या होय अवाज कम से कम मंडपनी बहार कासिंद्राम ना संभळाय तो चालશે आ मंडपनी बहार જાય એવું તો કંઈક કરો લાડવા તમારા માટે તૈયાર જ રખાય સરસ કાકાએ સરસ મજાના દાળ ભાત શાક આ બધું તમને જમાડવાના જ છે જોરથી બોલો બોલો શ્રી ભદ્રેશ્વર મહાદેવ કી જય સોમનાથ મહાદેવ કી જય ઓમ નમઃ રુદ્રમન્ય વૌતો જય ગવે નમઃ બાહુભ્યં મુદદે
गुरुमाय भूति पुरुगं जगत शिवेन वचसाद्वागेशाच्चात्पदामसि यथा नः सर्वमे जगदयक्षभग्गो शोभना असतो यवोचदधिवक्ता प्रथमो देव्यो विगग अहिश्च सर्वान् जम्बयश्च सर्वान् जातु धन्यो धराचिः परासुवा अशोकस्तारो अरुणहुतापपुरुः सुमङ्गलः देजैर्नक्षोरुद्रः अभिदृष्टो श्रेताः सहस्रगो वैकाद्गुहेर ईमहे नमोस्तुरीलकरीवाय सहस्राक्षाय मीडुगे अधोजे अस्य शतमानो हन्तेभ्यो करं नमः शास्त्रे हस्तैधवः परतो भगवो मम विजयन्दनो कवधेनो भेषल्यो मानवाहुरा अनेसन्नस्य जायिकवा भोरस्य रेखाङ्गदे बभूवते जानो हयास्मन् विश्वतुक्ष्मयव परिभुज परिदे धन्वनो हेतिरस्मान् प्रणक्तो विश्वतः अधो जयिकुलस्तमारे अस्यन्ते देहितम्बा अवदतियदानुष्वको सहस्राक्षाय कुलसुखे सहस्राक्षसते कुदे निषिद्ध सल्यानां मुखाशिवो नः सुमना भवो नमस्तायुधाय नादताय विष्णवे उभाभ्यां मुदते नमो बाहुभ्यां तव धन्वरे मानो महन्दमुदमानो अर्भगम्मानो क्षुन्दमुदमनलुक्षितं मानो मदेहे पितरं बोधमातरं मानः प्रियादं गोरुधरे रेखः मान आयुधिमानो गोपुमानो अश्वे गुरीरिकः मानो वीरानुद्रभामिनो परिरेह विघ्मन्तः सदामितवाहवामहे महशम्भवाय चमयोद्भवाय च नमः शङ्कराय नमयस्कराय च नमः शिवाय च शिवतराय च सुरुद्रेभ्यो जे अन्तरिक्षे एकं वा तैजवः तेभ्यो तेभ्यो नमोऽस्तु देनो बन्धु देनो मृडयन्तु दे जन्मिको जश्चरोद्वेष्टि जमे काञ्चन वेदभवा सुरुद्रेभ्यो जे अन्तरिक्षे जेकम्बर कविकवः तेभ्यो दश प्राचे दश लघेरा दश प्रदेशैर्दशो देव्यैर्दशो भुवः तेभ्यो नमोऽस्तु देनो बन्धु देनो मृडयन्तु ते जम्बिकभो वन्दे भक्तजनाशयं च वरदं
वन्दे शिवं शङ्करम् आत्मा त्वं विविधामतिः प्रचराः प्राणाः પૂજા સમાપ્ત થઈ છે અને પુષ્પાંજલિ અર્પવા માટે ઉજેરો નિર્દોષ પ્રસાદ સૌ જોશો મેક્સિમમ લાઈક સબસ્ક્રાઈબ કરજો મહાદેવની કૃપાને ભદ્રેશ્વર જય ભદ્રેશ્વર प्रवाह पावित स्थले